साजं त्रिवर्त संयुक्तानां ज्योति नमोस्तुते देवत्वं ब्रह्मरूपोऽसि ज्योतिषां प्रभुरव्यः सौभाग्य देहि पुत्रान् च सर्वान् कामान् च देहि मे दीपार्धं प्रार्थनापूर्वक नमस्कारान् समर्पयामि दीपार्धं प्रार्थनापूर्वक नमस्कारान् समर्पयामि। जय वेंकटेश महाराज की, जय वेंकटेश महाराज की, जय वेंकटेश महाराज की। आगमाताहं देवनां गमनातां दुराक्षरं शिवो नाम रूपाभ्यां या देव सर्वमङ्गला तयं संतनात् पुंसां सर्वतो जय मङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभव येषे मिङ्गवे वरजा मृदयोस्तो जनार्दन आपद महापार्थहारं दातारं सर्वसम्पदं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्तुते। ओम श्री लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम वाणी हिरण्यगर्भाभ्यां नमः। ओम शशिपुरंदराभ्यां नमः। ओम अरुंधति वशिष्ठाभ्यां नमः। ओम श्री सीतारामाभ्यां नमः। अदो निर्विघ्नेन परिसमाप्तां श्री महागणाधिपतिं पूजां च करिष्ये। नमस्कारं सुमगच्छ गदं च कपिलो गजकन्नकः लम्बोदरच्च विघ्नः विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रगजाननः वक्रतुण्डः शूर्पकर्णः हेरम्बः स्कन्दपूर्वजः षोडशैतान्नामानि यं पठे शृणुयादापि विद्यारम्भ विवाहेषु प्रवेश निर्गमे तथा संग्राम सर्वकार्येषु विघ्नस्थ न जायते। कलशन्तु गन्धं पुष्पो अक्षिन्तन कलस्य मुखे विष्णुः कंडे रुद्रस्तमाश्रितमूले तत्रस्थः ब्रह्ममातृगणा स्थितः कुक्षौतसागर सर्वे सप्तद्वीपः वसुन्धरा ऋग्वे दोदः यजुर्वेदसामवेदोऽद्यः दर्पणः अंगै च सहितः स्वरे कलशामस्माश्रितः यान्तु सर्वपूजा